इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्तसेमवालः। आदौ मुख्यवार्ताः। केन्द्रीय विधि न्याय संसदीय कार्यमन्त्री किरेन रिजिजू अद्य जम्मू विश्वविद्यालये भारत संविधानस्य डोगरी संस्करणस्य प्रथम संस्करणं विमोचितवान्। प्रधानमन्त्री नरेन्द्रमोदी अद्य चेन्नई विमानस्थात्रे नूतन एकीकृत टर्मिनल भवनस्य प्रथमचरणस्य उद्घाटनं विहितवान्। जम्मूकश्मीरस्य उपराज्यपाल मनोज सिन्हा अद्य रामवन मण्डले सनासर क्षेत्रे ट्यूलिप उद्यान सत्रस्य उद्घाटनं कृतवान्। राष्ट्रपतिः द्रौपदी मुर्मुवर्या असमस्य तेजपुर वायुसेना केन्द्रे सुखोई 30 MKI इत्यस्य युद्धक विमानस्य यात्रां विहितवती। अपि च इस्रायल देशेन अद्य दक्षिण लेबनान प्रान्ते गाजापट्टी क्षेत्रे फिलिस्तीन आतंकि समूहेषु प्रक्षेपास्त्रै प्रहारः कृतः। अथ वार्ताः विस्तरेण। केन्द्रीय विधि न्याय अथ संसदीय कार्यमन्त्री किरेन रिजिजू अद्य जम्मू विश्वविद्यालये भारत संविधानस्य डोगरी संस्करणस्य प्रथम संस्करणं विमोचितवान्। कार्यक्रमेऽस्मिन् सः अवोचत् यत् अनुवादितं संस्करणं सामान्यजनेभ्य न्याय प्रदानार्थम् अतीव सहायकं भविष्यति। तेनोदीरितं यत् सामान्यजनानां कृते न्यायं प्राप्तुं नियमस्य अवगमनम् आवश्यकम्। अतः मातृभाषा संस्करण उपक्रमेण इदं कार्यं सरलं भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य चेन्नई विमानस्थात्रे नूतन एकीकृत टर्मिनल भवनस्य प्रथमचरणस्य उद्घाटनं कृतवान्। अनेन सहैव विमानस्थात्रस्य क्षमता संवर्ध्य प्रतिवर्षं त्रिकोटियात्रिभ्य भविष्यति। या सम्प्रति प्रतिवर्षं 30 लक्षाधिक 2 कोटि मितेभ्य यात्रिभ्य अस्ति। द्वितीयचरणस्य समाप्तौ विमानस्थात्रस्य यात्रिक्षमतामिति संवर्ध्य प्रतिवर्षं 50 लक्षोत्तर 3 कोटि परिमिता भविष्यति। अस्याः परियोजनायाः निर्माणव्ययः 67 उत्तर 400 अधिक 2000 कोटिमितः अस्ति। अस्मिन्नवसरे तमिलनाडु राज्यस्य राज्यपालः आर एन रविः, मुख्यमंत्री एम के स्टालिनः, केन्द्रीय नागर विमानन अथ इस्पात मंत्री ज्योतिरादित्य सिंधिया, अन्ये गणमान्याः जनाः च उपस्थिताः आसन्। श्रीमोदिना सायंकाले चेन्नईतः चेन्नई कोयम्बटूर वन्दे भारत एक्सप्रेस रेलयानं ध्वजमुत्थाप्य यात्रायै सज्जीकृतम्। अनेन द्वयोरेव नगरयोर्मध्ये यात्रासमये न्यूनातिन्यूनं एकहोरायाः यात्रासमये न्यूनता आयास्यति। नूतनेन वन्दे भारत एक्सप्रेस रेलयानेन कोयम्बटूर सेलम इरोड तिरुपुर क्षेत्राणां निकटवर्तिनः जनाः, वस्त्रोद्योग सम्पृक्ताः उद्योगिनः, आईटी प्रशिक्षिताः छात्राः च लाभान्विताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी अद्य सिकन्दराबाद रेलस्थात्रे सिकन्दराबाद तिरुपति वन्दे भारत एक्सप्रेस रेलयानं ध्वजमुत्याप्य यात्रायै सज्जीकृतवान्। द्वयोः तेलुगुभाषी राज्ययोः तेलंगाना आन्ध्रप्रदेशयोः मध्ये प्रचाल्यमानं इदं द्वितीयं वन्दे भारत रेलयानम् अस्ति। रेलयानस्य प्रयाणात् पूर्वं सः विद्यार्थिभिः चालकदलेन च सह संवादम् अकरोत्। ध्यातव्यं यत् वन्दे भारत रेलयानं नलगोंडा गुंटूर ओंगोल नेल्लूर प्रभृतिषु रेलयानस्थात्रेषु विरम्य 10 होरायाः यात्रां 8:30 होरायां पूरयिष्यति। अस्मिन् अवसरे तेलंगानायाः राज्यपालः डॉ तिमिलसई सुन्दरराजन, रेलमन्त्री अनिल वैष्णवः, केन्द्रीय संस्कृति मन्त्री जी किशन रेड्डी च उपस्थिताः आसन्। अनन्तरं सः तेलंगानायां 55 अधिक 300 अधिक 11 सहस्र कोटितः अधिकानां रूप्यकाणां विविध विकास परियोजनानां उद्घाटनं भूमिपूजनं च विधाय सिकन्दराबाद परेड ग्राउण्ड इत्यत्र जनसभां सम्बोधयिष्यति। सममेव प्रधानमन्त्री सिकन्दराबाद रेलवे स्थात्रस्य पुनर्विकास परियोजनायाः आधारशिलां संस्थापयिष्यति। प्रधानमन्त्री मोदी अद्य सायं द्विदिवसीय यात्रायां मैसूरुनगरं सम्प्राप्स्यति। सः श्वः प्रातः बांदीपुर राष्ट्रियोद्यानं प्रति यास्यति। तदनन्तरं प्रधानमन्त्री जंगल सफारी इति वनयात्रायां गत्वा वनविभागस्य कर्मचारिभिः संवादं करिष्यति। जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा अद्य रामवन मण्डले सनासर क्षेत्रे ट्यूलिप उद्यानस्य उद्घाटनं कृतवान्। उपवनेऽस्मिन् 2.5 लक्षाधिकानि ट्यूलिप पुष्पाणि सन्ति। अवधेयमस्ति यत् एतानि पुष्पाणि रक्त पीत श्वेत नील वर्णात्मिकानि सन्ति। पूर्वं लघुभूखण्डे प्रवर्तमानस्य ट्यूलिप उद्यानस्य विस्तारः अस्मिन् वर्षे 40 कनाल पर्यन्तं कृतमस्ति, येन पर्यटकाः अधिकाः आकर्षिताः भविष्यन्ति।
सनासर ट्यूलिप उद्यानं जम्मूक्षेत्रस्य बृहत्तमोद्यानस्य स्थानम् अलंकरोति। जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा अद्य अवोचत् यत् जम्मू श्रीनगर राज्ययोः जलोपवनस्य विकासः एवञ्च रामवन उद्धमपुर कठुआ जम्मू राजौरी पुंज क्षेत्रेषु सांस्कृतिक केन्द्राणां विकासः स्थानीय क्षमतानां निर्माणं जीविकायाः प्रवर्धनम् अपि च उद्यमशीलतायाः अनुकूल वातावरणस्य निर्माणं च करिष्यति। सनासर पर्यटनस्थले जम्मूक्षेत्रस्य बृहत्तमस्य ट्यूलिप उद्यानस्य उद्घाटनं कुर्वन् उपराज्यपालेन एतत् उक्तम्। संस्कृत वार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। समयम् अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonai.com इत्यत्र अथ newsonair इति चलदूरभाषतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मूवर्या असमस्य तेजपुर वायुसेनाकेन्द्रे सुखोई 30 MKI इत्यस्य युद्धकविमानस्य यात्रां विहितवती। सन्न्यूनातिन्यूनं 30 निमेषान् यावत् विमाने आसीत् वायुसेनाकेन्द्रं प्रत्यागमनात् पूर्वं ब्रह्मपुत्र तेजपुर पुत्र गिरि मध्य भागे हिमालय पर्वत श्रृंखलायाः अवलोकनं कृतवती। ध्यानास्पदं वर्तते यत् राष्ट्रपतिः भारतीय सशस्त्र बलस्य सर्वोच्च सेनानायिका अस्ति। षडुत्तर शतं संख्याकस्य वायुसेनादलस्य चालक प्रमुखः दलनायकः नवीन कुमारः विमानस्य चालकः आसीत्। विमानेन समुद्रतलात् प्रायः 2 किलोमीटर मिते उच्चतास्तरे 800 किलोमीटर मितया गत्या उड्डयनं कृतम्। राष्ट्रपतिः मुर्मूवर्या युद्धकविमानेन उड्डयनं कृतवती। तृतीय राष्ट्रपतिः द्वितीया महिला राष्ट्रपति च अस्ति। अनन्तरं राष्ट्रपतिना दर्शक पुस्तिकायां यात्रोड्डयनावधौ स्वकीयानुभवानां विषये लिखितवती। तया लिखितं यत् भारतीय वायुसेनायाः सुखोई विमानेन यात्रानुभवः बहु रोमाञ्चकः आसीत्। सा प्रोक्तवती यत् एषः गौरवास्पदं विषयः अस्ति यत् भारतस्य रक्षाक्षमता जल स्थल वायु सीम्निषु समधिका जाता। राष्ट्रपतिना अस्मै उड्डयनयात्रायै भारतीय वायुसेना वायुसेना केन्द्रं तेजपुरः इति द्वावेव वर्धापितौ। इज़राइल देशेन अद्य दक्षिण लेबनान प्रान्ते गाजापट्टी क्षेत्रे च फिलिस्तीन आतंकि समूहेषु प्रक्षेपास्त्रै प्रहारः कृतः। इज़राइल सेना स्वकीये वक्तव्ये अकथयत् यत् इज़राइलस्य उत्तर क्षेत्रे लेबनानेन कृतान् प्रक्षेपास्त्रान् प्रहारान् विरुध्य तस्य प्रत्युत्तरे एतत् कार्याचरणं विहितम्। इज़राइल अधिकारिणः मते इज़राइल प्रहारस्य अनन्तरं पश्चिमतट समीपे गोलिका प्रहारकाण्डे इज़राइलस्य भगिनीद्वयं मृतौ। अस्मिन् सप्ताहस्य आरम्भे जेरूसलेम नगरस्य अल अक्सा मस्जिदे इज़राइल आरक्षिदलस्य कर्मिणः सहसान्वेषण कार्यस्य अनन्तरं अस्मिन् क्षेत्रे संघर्षः समधिकः वर्तते। केन्द्रीय गृहमन्त्री अमित शाहः सोमवासरात् अरुणाचल प्रदेशस्य द्विदिवसीय यात्रायां भविष्यति। यात्रायाः प्रथमदिने अरुणाचल प्रदेशस्य अंजव मण्डलस्य ग्रामे किबिथु नगरे वाइब्रेंट विलेज कार्यक्रमस्य शुभारम्भं विधास्यति। केन्द्रीय गृहमन्त्री किबिथु नगरे स्वर्ण जयन्ती सीमा प्रकाश कार्यक्रमस्यान्तर्गतं निर्मितानां अरुणाचल प्रदेश प्रशासनस्य नव सूक्ष्म जलविद्युत परियोजनानां उद्घाटनं च विधास्यति। एताः विद्युत परियोजनाः सीमावर्ति ग्रामेषु निवसितानां जनानां सशक्तीकरणं करिष्यति। अदाणी पावर इत्यस्य गोड्डा विद्युत संयंत्रात् बृहस्पतिवासरे रात्रौ बांग्लादेश विद्युत विकास परिषद BPDP इत्येतत् प्रति 50+400 मेगावाट विद्युत प्रेषितम्। सर्वकारीय समाचार संस्थानेन BSS इत्यनेन प्रोक्तं यत् अनन्तरं एतन्वितरणं वर्धयित्वा 50+700 मेगावाटमितं करिष्यते। BDP इत्यस्य आधिकारिक प्रवक्ता प्रोक्तवान् यत् गोडा विद्युत संयंत्रात् विद्युदापूर्ति यथावश्यकं शनै शनै वर्धिष्यते। सः पुनः प्रोक्तवान् यत् गोडा संयंत्रात् बांग्लादेशं प्रति गुणवत्तापूर्ण विद्युदापूर्तिः भवति। बृहस्पतिवासरात् व्यावसायिकापूर्तिं समारब्धात् पूर्वं झारखण्डस्य गोडा क्षेत्रे अडाणी पावर संयंत्रेण 14 दिवसेभ्य कार्याचरणस्य गुणवत्तापूर्वकं परीक्षणं कृतम्। इति वार्ताः।